प्रधानमंत्री नरेंद्र मोदी देशत्रयस्य यात्रां कृत्वा स्वदेशम् आयाति। यात्रायाः अन्तिमे चरणे फ्रांस राष्ट्रपतिं मिलितवान्। नेतृद्वयेन द्विपक्षीय सहयोग समेधनम् उद्दिश्य विचारविमर्शः कृतः। प्रधानमन्त्रिणा मोदिना फ्रांस राष्ट्रपतिं भारतम् आगन्तुम् आमन्त्रितवान्। यूक्रेन संकटम् आलक्ष्य प्रधानमन्त्रिणः मोदिनः अथ फ्रांस राष्ट्रपतेः मध्ये वार्ता। नेतृद्वयेन परिवर्तितस्थितौ रचनात्मकभूमिका निभालनाय भारत फ्रांस मध्ये सहयोगे सहमतिः प्रकटिता। प्रधानमन्त्री मोदी भारत नॉर्डिक शिखर सम्मेलने सहभागितां कृतवान्। कोविड महामार्याः अनन्तरं बहुपक्षीय सहयोगे ब्लू इकोनॉमी नवाचारे च बलम्। प्रधानमन्त्री कथितवान् कोविड सूच्यौषधं बौद्धिक सम्पदा अधिकारतः मुक्तं भवेत्। राष्ट्रपतिः रामनाथ कोविन्दः उत्तरपूर्वस्य यात्रायाम् अस्ति। राज्यचतुष्टयस्य चतुर्दिनात्मिकी एषा राष्ट्रपतेः यात्रा अस्ति। अद्य मिजोरम विश्वविद्यालयस्य 16 दीक्षान्तसमारोहे सहभागितां करिष्यति। कान्स् चलच्चित्रमहोत्सवे भारतं कंट्री ऑफ ऑनर इति सम्मानाय चितङ्गतम्। कान्स् इतिहासे प्रथमं तावत् केनापि देशेन गौरवोऽयं प्राप्तः। सूचनाप्रसारणमन्त्री अनुराग सिंह ठाकुरः उक्तवान् भारत फ्रांस देशयोः राजनयिकसम्बन्धानां 75-वर्षपूर्त्यवसरे सम्मानमेतत् अति महत्त्वपूर्णम्। अपि च IPL स्पर्धायाम् अद्य दिल्ली कैपिटल्स दलं सनराइजर्स हैदराबाद वृन्दं सम्मुखीकरिष्यति। गतदिने क्रीडितायां स्पर्धायां रॉयल चैलेंजर्स बेंगलुरु दलेन चेन्नई सुपर किंग्स वृन्दं 13 धावनाङ्कैः पराभूतम् आसीत्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमन्त्री नरेंद्र मोदी स्वीयां फ्रांस यात्रां सम्पाद्य स्वदेशं प्रत्यागच्छति। अनेन सहैव प्रधानमन्त्रिणः मोदिनः यूरोपीय महाद्वीपीया देशत्रयस्य यात्रापि सम्पन्नतां गता। यूरोप महाद्वीपस्य देशत्रयस्य यात्रायाः अन्तिमे चरणे प्रधानमन्त्री श्री नरेंद्र मोदी तत्रत्य राष्ट्रपतिम् इमैनुएल मैक्रोन् इत्यनेन साकम् अमिलत्। अस्मिन् अवधौ नेतृद्वयमध्ये महदुत्साहः दरीदृष्टः। अत्रान्तरे प्रधानमन्त्रिणं मोदिनं फ्रांस देशीयं राष्ट्रपतिं चान्तरा चर्चा जाता। उभाभ्यामपि नेतृभ्यां पारस्परिकहितसम्बद्धेषु विभिन्नेषु विषयेषु अथ च क्षेत्रीयेषु वैश्विकविषयेषु चर्चा कृता। प्रधानमन्त्री नरेंद्र मोदी स्वीयां फ्रांस देशीय यात्रां फलदायकत्वेन अवर्णयत्। श्री मोदी ट्वीट इति अंतर्जालीय संदेशमाध्यमेन उक्तवान् यत् मदीया फ्रांस यात्रा संक्षिप्ता किन्तु अतीव फलदायिका आसीत्। राष्ट्रपतिं मैक्रो इत्येनं माञ्च अन्तरा विभिन्नेषु विषयेषु चर्चा जाता। अहं भव्य स्वागतार्थं राष्ट्रपतिं मैक्रो वर्यं फ्रांस प्रशासनं च प्रति कार्तज्ञं प्रकटयामि। प्रधानमन्त्रिणः मोदिनः अथ फ्रांस देशस्य राष्ट्रपतेः मध्ये समाचरितवार्तायाः सूचनां प्रकाशयन् विदेशसचिवः कथितवान् यत् उभौ नेतारौ विभिन्नेषु प्रकरणेषु चर्चां कृतवन्तौ। Shri Narendra Modi has just concluded his brief visit to Paris, during which he met President Macron, congratulated him on being re-elected as the President of France, and held extensive discussions on a range of issues of bilateral, regional and global importance. नेतृद्वयम् अन्तरा द्विपक्षीय सहयोगसहितेषु सकलेषु प्रकरणेषु विचारविमर्शः विहितः। Two leaders held wide-ranging discussions on all the key areas of bilateral engagement, including in defense, space,
civil nuclear cooperation, and people to people linkages. They also discussed regional and global issues, including developments in Europe and in the Indo Pacific. India and France see each other as key partners in the Indo Pacific. प्रधानमन्त्रिणः मोदिनः अथ फ्रांस राष्ट्रपतेः मध्ये समाचरिते वार्तावधौ यूक्रेन सङ्कटम् आलक्ष्य अपि विचारविमर्शः विहितः. On Ukraine, there was a broad understanding of each other's position. The two leaders agreed that close coordination and engagement was important so that both India and France can play a constructive role in the evolving situation. In sum, it was a short yet substantive visit. A joint statement on the discussion is being released. For us, a path for accelerated progress in the relationship lies ahead of us. The Prime Minister has invited President Macron to visit India at the earliest possible opportunity. फ्रांस देशं सम्प्राप्तस्य प्रधानमन्त्रिणः मोदिनः विमानपत्तनस्थले भव्यं स्वागतं विहितम्. इतः पूर्वं प्रधानमन्त्री जर्मनी डेन्मार्क यात्रायाम् आसीत्, यत्र सः विभिन्नेषु आयोजनेषु सहभागं कृतवान्. प्रधानमन्त्रिणः नरेन्द्रमोदिनः फ्रांस राजधान्यां पेरिस नगर्यां प्लाजा एथनी इत्येतस्मिन् विश्रामालये प्राप्ते सति प्रवासि भारतीयैः तस्मै भव्यं स्वागतं समर्पितम्. हस्तेषु त्रिवारणिकं राष्ट्रियं ध्वजम् उत्तोल्य भारतीय समुदायस्य जनैः मोदी मोदी इति उद्घोषः समाचरितः. प्रधानमन्त्रिणा मोदिना अपि स्वागतं कुर्वद्भ्यः सर्वेभ्यः जनेभ्यः धन्यवादं प्रकटितम्. अथ तैः साकं संवादोऽपि समाचरितः. प्रधानमन्त्री मोदी बुधवासरे द्वितीये भारत नॉर्डिक शिखर सम्मेलने सहभागितां कृतवान्. सम्मेलने कोविड महामार्याः अनन्तरं बहुपक्षीय सहयोगे ब्लू इकोनॉमी नवाचारे च बलं दत्तम्. स्वच्छ हरितोर्जा नॉर्डिक देशेषु कौशलक्षमताः भारतस्य सम्भावनाभिः संयोजनाय अपि वार्ता विहिता. प्रधानमन्त्री कथितवान् यत् कोविड सूच्यौषधं बौद्धिक सम्पदा अधिकारतः मुक्तं भवेत्. प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य संदेश माध्यमेन आपदा अनुकूल अवसंरचना विषये ऐषमः अन्ताराष्ट्रियं सम्मेलनं सम्बोधितवान्. सः उक्तवान् यत् 2070-तमवर्षं यावत् भारतं नेट जीरो कार्बन उत्सर्जन लक्ष्यं प्राप्स्यति. अत्रान्तरे आधारभूत सेवा प्रदानम् उद्दिश्य भारतस्य प्रयासविषये प्रधानमन्त्री कथितवान् यत् भारतं सर्वाधिक निर्धनजनानाम् अथ वञ्चितवर्गाणाम् आवश्यकता पूरणाय प्रतिबद्धम् अस्ति. People must be at the heart of any infrastructure growth story, and that is exactly what we in India are trying to do. As we scale up the provision of fundamental services in India, from education to health, from drinking water to sanitation, from electricity to transport, and much more, we are also tackling climate change in a very direct way. That is why at COP26, we have committed to attain net zero by 2070 in parallel with our developmental efforts.
पूर्वोत्तरभारतस्य चतुर्दिवसीययात्रारतः राष्ट्रपतिः रामनाथकोविन्दः अद्य मिजोरम राज्यं प्राप्स्यति। राष्ट्रपतिः कोविन्दः तत्रत्य राजधान्याम् ऐजोल् नगर्यां मिजोरम विश्वविद्यालयस्य 16 दीक्षान्तसमारोहं सम्बोधयिष्यति। इतः प्राक् राष्ट्रपतिः कोविन्दः स्वीय असमयात्रावधौ स्वातन्त्र्यप्राप्तस्य अमृतमहोत्सवस्य एकस्य भागरूपेण पूर्वोत्तरभारतविकासमन्त्रालयद्वारा आयोजितस्य पूर्वोत्तरमहोत्सवस्य समापनसमारोहे सहभागं कृतवान्। अनेन सहैव राष्ट्रपतिः रामनाथकोविन्दः तामुलपुर इत्यत्र बोडो साहित्यसभायाः 61तमं वार्षिकसम्मेलनं समबोधयत्। राष्ट्रपतिः कोविन्दः सम्मेलनं सम्बोधयन् पूर्वोत्तरक्षेत्रे विहितानि विकासकार्याणि आलक्ष्य केन्द्रप्रशासनं राज्यप्रशासनं च भृशं श्लाघयत्। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः कान्स् चलच्चित्रमहोत्सवः इत्येतत् विषये समसूचयत् यत् ऐषमः वर्षे सम्पत्स्यमाणे कान्स् चलच्चित्रमहोत्सवे भारतम् आधिकारिकसम्मानितराष्ट्ररूपेण प्रतिभागं करिष्यति। कान्स् चलच्चित्रमहोत्सवः अयम् अस्य मासस्य 17 दिनाङ्कात् 28 दिनाङ्कं यावत् समायोक्ष्यते। अयं प्रथमः अवसरः विद्यते यदा महोत्सवे अस्मिन् ऑनर ऑफ कंट्री इति आधिकारिकसम्मानितराष्ट्रं क्रियते। अस्य वर्षस्य प्रारम्भे प्रारब्धा इयम् अभिनवपरम्परा भाविकाले अपि चलच्चित्रमहोत्सवे अपि यथावस्थमेव प्रवर्तयिष्यते। केन्द्रीयः गृहमन्त्री अमितशाहः अद्य पश्चिमबङ्गालस्य यात्रां प्रतिष्ठते। अमितशाहः स्वीययात्रावधौ फ्लोटिंग बॉर्डर आउटपोस्ट सतलुज इत्यत्र फ्लोटिंग बोट एम्बुलेंस इति तारणनौकायां हरितध्वजप्रदर्शनपुरस्सरं प्रवर्तयिष्यति। इतः अनन्तरं केन्द्रीयगृहमन्त्री अमितशाहः हरिदासपुर BPO इत्यत्र मैत्री संग्रहालयस्य आधारशिलां स्थापयिष्यति। सममेव प्रहरी सम्मेलने सहभागं करिष्यति। अमितशाहः सिलीगुड्याम् एकां जनसभाम् अपि सम्बोधयिष्यति। RBI इति भारतीय रिजर्व बैंकेन प्रमुख ऋणदरेषु उपचितेः घोषणा कृता अस्ति। एतदनु केन्द्रीय बैंकेन रेपो रेट इत्यत्र 40 बेसिस पॉइंट इति अंकवृद्धेः घोषणा कृता अस्ति। एतत् हि साम्प्रतं 4.4% कृतमस्ति। एषा घोषणा भारतीय रिजर्व बैंकस्य अध्यक्षेण शक्तिकांत दासेन विहिता। गते 2 वर्षावधौ प्रथमं तावत् ऋणवृद्धिदरेषु उपचितेः निर्णयः विहितः अस्ति। महार्घतायाः 17 मासस्य उच्चतमस्तरे प्राप्तेः अनन्तरम् एषः निर्णयः विहितः। भारतीय रिजर्व बैंकस्य मौद्रिकनीतिसमितिः एकमतेन सहमतिं प्रकटितवती यत् विकासे सहयोगेन सहैव महार्घतादरे नियन्त्रणं प्रवर्तमानकालस्य प्राथमिकता अस्ति। The Monetary Policy Committee voted unanimously to increase the policy repo rate by 40 basis points, by 40 basis points to 4.40% with immediate effect. Consequently, the standing deposit facility rate stands adjusted to 4.15% and the marginal standing facility rate and bank rate to 4.65%. The MPC also decided to unanimously remain accommodative while focusing on withdrawal of accommodation to ensure that inflation remains within the target going forward while supporting growth. अद्य डेल्ही कैपिटल्स अथ च सनराइजर्स हैदराबाद इत्यनयोः दलयोर्मध्ये संघर्षः भविष्यति।
सनराइजर्स हैदराबाद दलम् अद्य विजयं प्राप्य अन्तिमचतुर्षु दलेषु स्थानं प्राप्तुकामं वर्तते। अधुना एतत् दलं 5 विजयेन साकं पदकतालिकायां पञ्चमं स्थानं भजते। अपरतः डेल्ही कैपिटल्स इति विजयं प्राप्य पदकतालिकायां स्वीये प्रदर्शने परिष्कर्तुं वाञ्छति। इंडियन प्रीमियर लीग इति क्रिकेट महाकुंभे ह्यः क्रीडिते एकस्मिन् द्वन्द्वे रॉयल चैलेंजर्स बैंगलोर इत्येतत् दलं चेन्नई सुपर किंग्स इत्येतत् दलं 13 धावनाङ्कैः पराजयत्। प्रथमं क्रीडता रॉयल चैलेंजर्स बैंगलोर इत्येतत् दलेन 73 धावनाङ्कान् समधिगतवत्। प्रत्युत्तरे चेन्नई सुपर किंग्स इत्येतत् दलं विनिर्धारितेषु 20 क्षेपचक्रेषु 66 धावनाङ्कान् एव समधिगतवत्। अनेन विजयेन सह रॉयल चैलेंजर्स बैंगलोर इत्येतत् दलं पदकतालिकायां चतुर्थस्थानम् अधिगच्छत्। रियाल मैड्रिड दलं चैंपियंस लीग इति पादकन्दुक स्पर्धामालिकायाः निर्णायकचक्रे प्राविशत्। उपान्त्यचक्रे रियाल मैड्रिड मैनचेस्टर सिटी इत्येतत् दलं 1 विरुध्य अङ्कत्रयेण पराजयत्। निर्णायकचक्रे रियाल मैड्रिड दलं लिवरपूल दलं सम्मुखीकरिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।